आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूत ईयसे। द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो धेहि भेषजम्। ततो नो मह आवह वात आवातु भेषजम्। शम्भोर्मयो भूर्नो हृदे प्रण आयोगुंषितारिषत्। इन्द्रस्य गृहोऽसि तं त्वा प्रपद्ये स गुःसाश्वः सहयं मे अस्ति तेन। आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूत ईयसे। द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो धेहि भेषजम्। ततो नो मह आवह वात आवातु भेषजम्। शम्भोर्मयो भूर्नो हृदे प्रण आयोगुंषितारिषत्। इन्द्रस्य गृहोऽसि तं त्वा प्रपद्ये स गुःसाश्वः सहयं मे अस्ति तेन। आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूत ईयसे। द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो धेहि भेषजम्। ततो नो मह आवह वात आवातु भेषजम्। शम्भोर्मयो भूर्नो हृदे प्रण आयोगुंषितारिषत्। इन्द्रस्य गृहोऽसि तं त्वा प्रपद्ये स गुःसाश्वः सहयं मे अस्ति तेन। आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूत ईयसे। द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो धेहि भेषजम्। ततो नो मह आवह वात आवातु भेषजम्। शम्भोर्मयो भूर्नो हृदे प्रण आयोगुंषितारिषत्। इन्द्रस्य गृहोऽसि तं त्वा प्रपद्ये स गुःसाश्वः सहयं मे अस्ति तेन। आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूत ईयसे। द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो धेहि भेषजम्। ततो नो मह आवह वात आवातु भेषजम्। शम्भोर्मयो भूर्नो हृदे प्रण आयोगुंषितारिषत्। इन्द्रस्य गृहोऽसि तं त्वा प्रपद्ये स गुःसाश्वः। सहयं मे अस्ति तेन। आवातवाहि भेषजं विवातवाहि यद्रपः त्वगं हि विश्वभेषजो देवानां दूत ईयसे। द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो धेहि भेषजम्। ततो नो मह आवह वात आवातु भेषजम्। शम्भोर्मयो भूर्नो हृदे प्रण आयोगुंषितारिषत्। इन्द्रस्य गृहोऽसि तं त्वा प्रपद्ये स गुःसाश्वः सहयं मे अस्ति तेन। आवातवाहि भेषजं विवातवाहि यद्रपः त्वगं हि विश्वभेषजो देवानां दूत ईयसे। द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो धेहि भेषजम्। ततो नो मह आवह वात आवातु भेषजम्। शम्भोर्मयो भूर्नो हृदे प्रण आयोगुंषितारिषत्। इन्द्रस्य गृहोऽसि तं त्वा प्रपद्ये स गुःसाश्वः सहयं मे अस्ति तेन।